तस्मात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदनॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये श्रीलक्ष्मी वेङ्कटेशाय नमः। नानाविधपरिमलपत्रपुष्पाक्षतनामावलिपूजां समर्पयामि। हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामः संवरुजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह्वये श्रीर्मा देवी जुजदां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वह्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवदुष्टामुदाराम् तां पद्मिनीं चरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां